गणेशकवचं। गौर्युवाच। एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा। दैत्या नानाविधा दुष्टाः साधुदेवा द्रुहखलाः। अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बुद्धुमर्हसि। मुनिरुवाच। ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्यं युगे। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं। द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः। नयने भालचन्द्रस्तु गजास्यस्तवोष्ठपल्लवौ। जिह्वां पातो गणाक्रीडश्चिचबुकं गिरिजासुतः। पादं विनायकः पातु दन्तान् रक्षतु दुर्मुखः। श्रवणौ पाशं पाणिस्तु नासिकां चिन्तितार्थतः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वो पृष्ठं विघ्नहरः शुभः। लिङ्गं गुञ्जं सदा पातु वक्रतुण्डो महाबलः। गणाक्रीडो जानुजङ्घे ऊरु मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फो सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः। अङ्गुलीश्च नखान् पातु पद्महस्तो रिनाशन। सर्वाङ्गनिमयूरेषु विश्वव्यापी सदावतु। अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः। दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्याद्वायव्यां गजकर्णकः। कौबेर्यां निधिपः पायादीशान्यामीशनन्दनः। दिवोऽव्यालेल नन्दस्तु रात्रौ सन्ध्यासु विघ्नहरत्। राक्षसासुरवेतालग्रहभूतपिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमस्मृतिः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं। वपुर्धनं च धान्यश्च ग्रहदारान् सुतान् सखीन्। सर्वायुधरः पौत्रान् मयूरेशो वता सदा। कपिलो जाबिकं पातु गजाश्रवान्विकटोऽवतु। गूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः। न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसार तनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्ध्रुवं। मारणोच्चटनाकर्षस्तम्भमोहनकर्मणि। सप्तवारं जपेदेतद्दिननामेकविशन्तिम। तत्तत्फलमवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत्तावद्दिनानि च। कारागृहगतं सद्यो राज्ञावद्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतत् त्रिवारतः। स राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं। मुद्गलाय च तेनाथ माण्डव्याय महर्षये। मह्यं च प्राह कृपया कवचं सर्वसिद्धिदं। न देयं भक्तिहीनाय देयं श्रद्धावते शुभम्। अनेनास्य कृता रक्षा न बाधास्य भवेत् कचित्। राक्षसासुरवेताल दैत्यदानवसंभवा।